येळकोट येळकोट जय मल्हार सदानंदाचा येळकोट श्री मल्हारी स्तोत्र श्री शंकरावतारोऽयं खंडराजो महामती तस्मै महालशेषाय मणिमल्लारये नमः ऋषीणां यस्तपःसिद्ध्या अवतीर्य महीतले दैत्याननाशयस्तस्मै मणिमल्लारये नमः यो वेदमयामास्ताय महाश्वमपराजितं जङ्घे दैत्यरिपुं तस्मै मणिमल्लारये नमः पीतवस्त्रपरिधान पीताभरणभूषितः त्रैलोक्यवन्दितस्तस्मै मणिमल्लारये नमः मार्गशीर्षे महामासे प्रत्यब्दं जन्मोत्सवः यो विष्टदो विभुस्तस्मै मणिमल्लारये नमः देवाः प्रतापमार्तण्ड भैरवाः शत्रुकृन्तनः सर्वापत्तिहरस्तस्मै मणिमल्लारये नमः खण्डराज प्रसीद त्वं सर्वापत्तिमपाकुरु पाहि मां त्वं प्रभो तुभ्यं मणिमल्लारये नमः कायेन मनसा वाचा येऽपराधा मया कृता तान् क्षमस्व प्रभो तुभ्यं मणिमल्लारये नमः खण्डराजस्तुतिमिमां त्रिसन्ध्यं यः पठेद्विजः सर्वान् कामान् स आप्त्वेह शिवलोके महीयते।